ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 6 श्लोका 10। ईदृक् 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 जगन्मय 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 वपुः वपुः वपुः। ईदृक् जगन्मय वपुः ईदृक् जगन्मय वपुः ईदृक् जगन्मय वपुः तव कर्मभाजां तव कर्मभाजां तव कर्मभाजाम्। ईदृक् जगन्मय वपुस्तव कर्मभाजाम् ईदृक् जगन्मय वपुस्तव कर्मभाजाम् ईदृक् जगन्मय वपुस्तव कर्मभाजाम्। कर्म अवसान कर्म अवसान कर्म अवसान कर्मावसान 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 समये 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 कर्मावसान समये कर्मावसान समये कर्मावसान समये रमणीयम् आहुः रमणीयम् आहुः रमणीयम् आहुः रमणीयमाहुः रमणीयमाहुः रमणीयमाहुः। कर्मावसानसमये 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 रमणीयमाहुः रमणीयमाहुः रमणीयमाहुः। कर्मावसानसमये रमणीयमाहुः कर्मावसानसमये रमणीयमाहुः कर्मावसानसमये रमणीयमाहुः। ईदृक् जगन्मय वपुस्तव कर्मभाजाम् ईदृक् जगन्मय वपुस्तव कर्मभाजाम् ईदृक् जगन्मय वपुस्तव कर्मभाजाम्। कर्मावसानसमये रमणीयमाहुः कर्मावसानसमये रमणीयमाहुः कर्मावसानसमये रमणीयमाहुः। ईदृक् जगन्मय वपुस्तव कर्मभाजाम् कर्मावसानसमये रमणीयमाहुः ईदृक् जगन्मय वपुस्तव कर्मभाजाम् कर्मावसानसमये रमणीयमाहुः ईदृक् जगन्मय वपुस्तव कर्मभाजाम् कर्मावसानसमये रमणीयमाहुः। तस्य अन्तर आत्मवपुषे तस्य अन्तर आत्मवपुषे तस्य अन्तर आत्मवपुषे तस्यान्तरात्मवपुषे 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 विमलात्मने ते विमलात्मने ते विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते। वातालयाधिप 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 नमः अस्तु नमः अस्तु नमः अस्तु नमोस्तु नमोस्तु नमोस्तु। निरुन्धि रोगान् निरुन्धि रोगान् निरुन्धि रोगान्। वातालयाधिप नमोस्तु निरुन्धि रोगान् वातालयाधिप नमोस्तु निरुन्धि रोगान् वातालयाधिप नमोस्तु निरुन्धि रोगान्। तस्यान्तरात्मवपुषे विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते तस्यान्तरात्मवपुषे विमलात्मने ते। वातालयाधिप नमोस्तु निरुन्धि रोगान् वातालयाधिप नमोस्तु निरुन्धि रोगान् वातालयाधिप नमोस्तु निरुन्धि रोगान्। ईदृक् जगन्मय वपुस्तव कर्मभाजाम् कर्मावसानसमये रमणीयमाहुः ईदृक् जगन्मय वपुस्तव कर्मभाजाम् कर्मावसानसमये रमणीयमाहुः ईदृक् जगन्मय वपुस्तव कर्मभाजाम् कर्मावसानसमये रमणीयमाहुः। तस्यान्तरात्मवपुषे विमलात्मने ते
वातालयाधिप नमोऽस्तु निरुन्धिरोगान् तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् ईदृग्जगन्मयवपुस्तव कर्मभाजा कर्मावसानसमये रमणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मनेते वातालयाधिप नमोऽस्तु निरुन्धिरोगान्